भवत्येन चेदं ययेतत् योऽस्मादुत्तीर्णरूप खलु सकलमिदं भासितं यस्य भासा यो वाजां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्रा नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते यन्माधो कर्म नाम स्फुटमिह गुणदोषादिकं वानयस्मिन् लोकानामुदयेय स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुधररूपो विभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते नो दिव्यं जन्न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्मजारिं गुणमपि सदसद्वाविदे रूपमाहुः शिष्टं यत्स्वानिषेधे सदि निगमसदैर्लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैर्भूतग्रामेन्द्रियादैरपि सकलजगत्स्वप्नसङ्कल्पकल्पम् भूयः संहृत्य सर्वं कमठैव पदाज्ञात्मना कालशक्त्या गम्भीरे जायमाने तमसि विधिमिरो भासि तस्मै नमस्ते शब्दब्रह्मेति कर्मेत्यनुरिति भगवन् काल इत्यालवन्ति त्वामेकं विश्वभेदं सकलमयतया सर्वदा कल्प्यमानम् वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिदं दत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा तत्तेया सावविद्या गुणफणिमदिबद्धिश्वदृश्यावकाशम् विद्यात्वं सैव यादाश्रुतिवचनलवैर्यत्कृपास्यन्तलाभे संसारारण्यसद्यश्चूडनपरसुधा मेदिव तस्मै नमस्ते